सर्वेभ्यः नमस्काराः। वयम् आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्या शिल्पनैपुणम्। सर्वेभ्यः अद्यतनीय कक्षां प्रति स्वागतम्। गतकक्षायाम् एकः विषयः त्यक्तः आसीत्। यथेन्द्रशक्तिस्वरतोपराधात् इति एकम् आगच्छति, तत् त्यक्तमासीत्। तं विषयम् उक्त्वा मातृषि अग्रे गमिष्यति। दृश्यते खलु आचार्य? दृश्यते दृश्यते। अस्तु, इदानीं पूर्वम् एकः विषयः तत्र त्यक्तः आसीत्। दुष्टशब्दः इति व्याकरणशास्त्रस्य प्रयोजनम् इति तत्र उक्तम्। तेन कः अर्थः विवक्षितः इति चेत् तत्र एकः श्लोकः स्वीकृतः। दुष्टः शब्दः स्वरतः वर्णतः वा मिथ्या प्रयुक्तः न तमर्थमाह। स वाग्वज्रः यजमानं हिनस्ति यथेन्द्रशत्रुः स्वरतोपराधात् इति। कः अस्य श्लोकस्य अर्थः इति चेत् यः शब्दः स्वरतः अथवा तु वर्णतः यदि दुष्टः प्रयुज्यते तर्हि सः मिथ्याभूतः शब्दः न तमर्थमाह। तमर्थम् इत्यनेन यः तेन शब्देन विवक्षितः अर्थः तमर्थं न आह। सः मिथ्याभूतः शब्दः विवक्षितम् अर्थं न प्रतिपादयति इत्यर्थः। तादृशः यः शब्दः अस्ति सः शब्दः वाग्वज्रः भवति। वागेव वज्रः, वाग्वज्रः इति विशेषणं विशेष्येण बहुलम् इत्यनेन सूत्रेण तत्र तत्पुरुषसमासः विधीयते। वागेव वज्रः अर्थात् सः दुष्टः इदानीम् सः शब्दः दुष्टः प्रयुक्तः इति कृत्वा सः शब्दः एव वज्रः भवति। वज्रः इत्युक्ते हिंसां जनयति, अतः सः शब्दः एव वाग्वज्रः इत्यनेन कथ्यते। तादृशः यः वाग्वज्रः शब्दः सः यजमानं हिनस्ति, यजमानं हिंसां जनयति इत्यर्थः। यथा तत्र उदाहरणत्वेन इन्द्रशत्रुर्वर्धस्व इति एकम् उदाहरणं स्वीक्रियते। इन्द्रशत्रुः इति यः शब्दः सः स्वरतः दुष्टः प्रयुज्यते इति कृत्वा यजमानमेव तत्र हिंसां जनयति इति तत्र उच्यते अग्रे। प्रायः इयं कथा सर्वैरपि ज्ञायते इति चिन्तयामि। इन्द्रस्य अनन्तरं वृत्रासुरयोः मध्ये यदा युद्धं भवति तदा वृत्रः अहम् इन्द्रं मारयामि इति धिया इत्युक्ते मम शक्तिवर्धनं भवतु इति कृत्वा सः एकं यागं करोति। तत्र यागकरणवेलायाम् एकः मन्त्रः प्रयुज्यते। कः मन्त्रः इति चेत् इन्द्रशत्रुर्वर्धस्व इति एकः मन्त्रः इति मन्त्रः इत्यपेक्षयापि सः तस्य ऊहां करोति, ऊह्यते तत्र सः मन्त्रः। वस्तुतः सः मन्त्रः नास्ति, परन्तु यागकरणवेलायां तस्य ऊहा क्रियते। इन्द्रशत्रुर्वर्धस्व इति मन्त्रस्य अस्य अर्थः कः विवक्षितः वर्तते इत्युक्ते इन्द्रस्य शत्रु यः वृत्रः तस्य वर्धनं भवतु इति अस्य अर्थः विवक्षितः वर्तते। परन्तु सः वृत्रः किं करोति इत्युक्ते यदा इन्द्रशत्रुर्वर्धस्व इति मन्त्रस्य प्रयोगं करोति तदा तेन तत्र अन्तोदात्तस्वरः प्रयोक्तव्यः। अन्तोदात्तस्वरः तावत् तेन प्रयोक्तव्यः वर्तते, परन्तु सः किं करोति इत्युक्ते आदि उदात्तस्वरं प्रयुङ्क्ते वृत्रः। तेन यदि आद्युदात्तस्वरः तर्हि तत्र द्विधा समासः भवितुमर्हति। इन्द्रशत्रु इत्यत्र समासः द्विधा। कथम् इति चेत् एकः तावत् तत्पुरुषसमासः, द्वितीयः बहुव्रीहिः।
कथं तत्पुरुषः इति चेत् इन्द्रः शत्रुः इन्द्रशत्रुः इन्द्रस्य शत्रुः इन्द्रशत्रुः इति षष्ठी तत्पुरुषः भवितुमर्हति अथवा इन्द्रः शातयिता यस्य इति बहुव्रीहिः वा वक्तुं शक्यते द्विधा अत्र समासः कर्तुं शक्नुमः वयम् इदानीं वस्तुतः तावत् अत्र तत्पुरुषः विवक्षितः इन्द्रस्य शत्रुः इन्द्रशत्रुः इति तत्पुरुषसमासः यदि अस्माभिः उच्यते तर्हि तेन यः विवक्षितः अर्थः सः अर्थः इदानीम् अस्माभिः प्रतिपादयितुं शक्यते प्रकृते एकः विषयः ज्ञातव्यः वर्तते अत्र यः शत्रुशब्दः वर्तते तस्य रूढ्यर्थः न स्वीकर्तव्यः वर्तते शत्रुशब्दस्य अर्थद्वयम् इदं प्रायः सर्वैरपि ज्ञायते इति चिन्तयामि शब्दाः त्रिधा भवन्ति रूढाः यौगिकाः योगरूढाः इति इदं ज्ञायते खलु आं महोदय सम्यक् तर्हि प्रकृत सतानां त्रिधा विभागः किञ्चित् विस्तरेण वदति चेत् इतोपि अस्तु तत्र रूढः शब्दः इत्युक्ते शास्त्रकल्पित अवयवैः यः अर्थः प्रतिपद्यते तमर्थं त्यक्त्वा भिन्नः अर्थः यदि स्वीक्रियते शब्दस्य तर्हि सः रूढः अर्थः इति वक्तुं शक्यते अहम् उदाहरणमेकं दर्शयामि यथा मणि इति एकः शब्दः वर्तते मणि इति तत्र मण इति धातोः औणादिकः मणि इति शब्दः मनधातोः उणादिप्रत्ययः एकः विधीयते तेन मणि इति शब्दः साध्यते वस्तुतः अस्माभिः लोके तावत् मणि इति शब्दः आभरणार्थे प्रयुज्यते आभरणविशेषे मणि शब्दस्य प्रयोगः क्रियते सः वस्तुतः रूढः अर्थः धातुना निष्पन्नः सः वस्तुतः अर्थः न मनज्ञाने इति धातुः तेन धातुना आभरणार्थः वस्तुतः न प्रतीयते शास्त्रावयव कल्पितः अर्थः सः न धातुना सः आभरणार्थः न प्रतिपद्यते अपि तु ज्ञानार्थः इति वा अथवा परिमाणार्थः वा वक्तव्यश्चेत् मणि इति शब्दः प्रयोक्तुं शक्यः परन्तु लोके अस्माभिः मणि इति शब्दः तावत् आभरणार्थे प्रयुज्यते तर्हि सः रूढः इत्युक्ते शास्त्रावयव कल्पितः अर्थः सः न मन ज्ञाने इति धातुना प्राप्तः अर्थः सः न इति कृत्वा सः रूढः इति वक्तुं शक्यते अवगतं वा आम् स्पष्टम् द्वितीयः अर्थः वर्तते यौगिकाः शब्दाः इति द्वितीयः अर्थः यौगिकाः इत्यनेन शास्त्रकल्पित अवयवैः यः अर्थः प्रतिपाद्यते सः एव अर्थः यदि स्वीक्रियते तर्हि सः यौगिकः इत्यर्थः उच्यते यथा इदानीम् अयमेव शब्दः उदाहरणत्वेन पङ्कजः इति शब्दः उदाहरणत्वेन स्वीकर्तुं शक्यते पङ्कजः इत्युक्ते पङ्के जातः पङ्कजः इति अस्माभिः प्रयोगः क्रियते यथा तत्र मण्डुकः इत्यर्थः मण्डुकः पङ्के जायते इति कृत्वा पङ्कजशब्देन वयं मण्डुकं गृह्णीमः मण्डुकार्थं स्वीकुर्मः तर्हि शास्त्रावयवैः कल्पितः यः अर्थः वर्तते सः एव अर्थः अस्माभिः यत्र स्वीक्रियते अतः सः यौगिकः अर्थः इति वक्तुं शक्यते एवं तृतीयः वर्तते योगरूढः इति अर्थात् शास्त्रावयवकल्पितः यः अर्थः सः अपि अर्थः स्वीक्रियते तेन सह तद्भिन्नः अपि कश्चन अर्थः स्वीक्रियते चेत् सः योगरूढः शब्दः भवति यथा अयमेव पङ्कजशब्दः एव उदाहरणत्वेन वक्तुं शक्यते पङ्के जातः पङ्कजः इति अस्माभिः उच्यते तत्र मण्डुकः इत्यपि अर्थः स्वीक्रियते कमलम् इत्यपि अर्थः अस्माभिः तत्र स्वीक्रियते अर्थद्वयमपि तर्हि अयं शब्दः योगरूढः इति कथ्यते
इत्युक्ते शास्त्रकल्पित अवयवैः यः अर्थः प्रतिपद्यते सः अपि अर्थः स्वीक्रियते, तेन सह तद् भिन्नार्थोऽपि स्वीक्रियते इति कृत्वा अयं योगरूढः इति कथ्यते। अवगतं वा? त्रिधा अर्थः अवगतः वा? आम् आम् स्पष्टम्। तर्हि प्रकृते इदानीम् अत्र इन्द्रशत्रुर्वर्धस्व इन्द्रशत्रुः इति यद् अस्माभिः उदाहरणं स्वीकृतं प्रकृते, तत्र यः शत्रुः इति शब्दः सः अमित्रम् इत्यर्थं वक्ति, अमित्रार्थे रूढः वर्तते। एवं खलु? शत्रुशब्दः इत्युक्ते अस्माभिः अमित्रं यः भवति तस्य कृते अस्माभिः शत्रु इति प्रयोगः क्रियते। तर्हि शत्रु शब्दस्य रूढिः तावत् अमित्रार्थे वर्तते। एवं वा? तर्हि प्रकृते तावत् यदि अमित्रम् इत्यर्थः अस्माभिः स्वीक्रियते तर्हि अत्र कोऽपि दोषः एव न सम्भवति। इन्द्रशत्रु इत्यत्र इन्द्रस्य शत्रुः इन्द्रशत्रुः इति तत्पुरुषः स्वीक्रियते चेत् इन्द्रस्य अमित्रं यः वृत्रः इत्यर्थः प्राप्यते। अस्तु, बहुव्रीहिं स्वीकुर्मः। इन्द्रस्य शत्रुः, न क्षम्यताम्, इन्द्रः शत्रुः यस्य, कस्य? वृत्रस्य एव इन्द्रः शत्रुः। तर्हि यदि अस्माभिः अत्र रूढ्यर्थः स्वीक्रियते तर्हि अत्र कोऽपि दोषः न सम्भवति। वृत्रः इत्येव एकः एव अर्थः अत्र प्राप्यते इति कृत्वा। परन्तु यदि यौगिकः अर्थः स्वीक्रियते, अर्थात् शत्रु इति शब्दस्य शातयिता इति यः अर्थः, शातयिता इत्युक्ते मारयिता इत्यर्थः। शत्रुशब्दस्य यः यौगिकः अर्थः वर्तते शातयिता इत्यर्थः, सः अर्थः यदि अत्र प्रकृते आश्रीयते तर्हि अत्र कश्चन दोषः सम्भवति। समासभेदे सति अर्थभेदोऽपि आयाति अत्र इति कृत्वा प्रकृते शत्रु इति शब्दस्य रूढार्थः न स्वीकर्तव्यः वर्तते, अपि तु यौगिकार्थः स्वीकर्तव्यः। तर्हि यौगिकार्थः कः इति चेत् शातयिता इत्यर्थः। शातयिता इति शब्दः कथं सिद्ध्यति इति सिद्धिः ज्ञायते वा? हरि ओम्। श्रूयते श्रूयते। तर्हि शातयिता इति यः शब्दः इदानीं मया प्रयुक्तः तस्य शब्दस्य सिद्धिः ज्ञायते वा? अस्तु, तर्हि अहम् एकवारम् उक्त्वा अग्रे गच्छामि। शत इति धातोः निजन्तात् शत इति धातोः यदा णिच् प्रत्ययः विधीयते हेतुमति च इत्यनेन सूत्रेण तदा णिच् इत्यत्र नकार चकारयोः लोपः भवति। नकारचकारयोः लोपे सति इकारः केवलः शिष्यते। तदा अत उपधायाः इत्यनेन सूत्रेण णिच् प्रत्ययः णित् इति कृत्वा नित्वात् अत उपधायाः इत्यनेन सूत्रेण उपधावृद्धिः भविष्यति। उपधा तावत् उपधात्वं तावत् शकारोत्तरवर्ती यः अकारः तस्य, अतः तस्य वृद्धिः, वृद्ध्याम् अकारस्य स्थाने आकारः आदिश्यते, शातु इ इति भवति। शाति इति निजन्तम् एकं धातु इदानीम् उत्पद्यते। निजन्तस्य केन धातुसंज्ञा इति चेत् त्राद्यन्ता धातवः इत्यनेन सूत्रेण तस्य धातुसंज्ञा। शाति इति निजन्तात् नुल् त्रिचोः इत्यनेन सूत्रेण त्रिच् प्रत्ययः क्रियते। ततः चकारस्य इत्संज्ञा भवति। तृ इत्यत्र विद्यमानः यः ऋकारः वर्तते तस्य ऋकारस्य स्थाने ऋदुशनस्फुरुदंसो नेहसां च इत्यनेन सूत्रेण अनङ् इति कश्चन आदेशः विधीयते। तस्य च अप्तृन्त्रिच् इत्यनेन सूत्रेण अनङ् इति यः आदेशः कृतः तस्य यः अकारः वर्तते तस्य दीर्घः क्रियते, आनङ् इति भवति। शाति आनङ् इति स्थिते आर्धधातुकस्य इड्वलादेः इत्यनेन सूत्रेण इडागमः विधीयते। शाति इट् ता इति भवति। नकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन सूत्रेण लोपः क्रियते। शाति इ ता इति स्थिते
सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण शाति इत्यत्र विद्यमानः यः इकारः तस्य गुणे एचोयवायावः इत्यनेन सूत्रेण इकारस्य स्थाने अयादेशे शातयिता इति शब्दः सिद्ध्यति। तस्य च सुप्तिङन्तं पदम् इत्यनेन सूत्रेण पदसंज्ञा। अवगता वा सिद्धिः? स्पष्टं। गुणः केन भवति? सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण। अस्तु अस्तु। इकारस्य स्थाने गुणे तस्य एकारस्य एचोयवायवः इत्यनेन सूत्रेण अयादेशे शातयिता इति शब्दः सिद्ध्यति। तर्हि अत्र प्रकृते इन्द्रशत्रु इत्यत्र यः प्रयुक्तः शत्रुशब्दः सः शातयिता अर्थात् मारयिता इत्यर्थे प्रयुक्तः वर्तते। यदि अत्र प्रकृते इदानीं तेन यजमानेन इन्द्रशत्रु इत्यत्र अन्तोदात्तः प्रयोक्तव्यः वर्तते, अर्थात् तत्पुरुषसमासः अत्र प्रकृते वक्तव्यः अस्ति। इन्द्रस्य शत्रुः इन्द्रशत्रुः कः? वृत्रः। इन्द्रशत्रुः इत्यत्र शत्रु इति यः शातयिता इति यः अर्थः वर्तते सः शातयिता इति विशेषणं तावत् तत्पुरुषस्वीकारे वृत्रे अन्वयं प्राप्नोति। इन्द्रस्य शत्रुः अर्थात् शातयिता कः? वृत्रः इति। तर्हि तत्पुरुषसमासे शातयिता इति यद् विशेषणं तत् वृत्रे अन्वयं प्राप्नोति। सम्यक् वा? यदि अत्र बहुव्रीहिः स्वीक्रियते, बहुव्रीहि समासः उच्यते, तर्हि बहुव्रीहिः कथम्? इन्द्रः शत्रुः यस्य, कस्य? वृत्रस्य। इन्द्रः शातयिता यस्य इति यदि उच्यते बहुव्रीहि समासः, तर्हि तदा शातयिता इति यद्विशेषणं तत् इन्द्रे अन्वयं प्राप्नोति। इन्द्रः शातयिता यस्य, कस्य? वृत्रस्य। तर्हि यदि तत्पुरुषसमासः तर्हि शातयिता इति यद्विशेषणं तद् वृत्रे अन्वयं प्राप्नोति। यदि क्षम्यतां, यदि बहुव्रीहि समासः तर्हि इन्द्रः शातयिता यस्य इति बहुव्रीहि समासस्वीकारे शातयिता इति यद्विशेषणं तत् इन्द्रे अन्वयं प्राप्नोति। यदि शातयिता इति शब्दस्य वृत्रे अन्वयः जायमानः तर्हि अस्मभ्यं यः अर्थः विवक्षितः सः इष्टार्थः सिद्ध्यति। परन्तु सः यजमानः तत्र अन्तोदात्तस्वरं न प्रयुङ्क्ते। अन्तोदात्तस्वरः यदि तर्हि तत्र तत्पुरुषसमासः भवितुमर्हति। तत्पुरुषसमासे सति अन्तोदात्तस्वरः विधीयते। यदि बहुव्रीहि समासः तर्हि तत्र आदि उदात्तस्वरः विधीयते। सम्यक् वा? तेन यजमानेन अन्तोदात्ते प्रयुक्तव्ये आदि उदात्तः प्रयुज्यते। तर्हि इदानीं तत्पुरुषसमासः, तत्पुरुषेण यः अर्थः अत्र प्राप्तव्यः सः अर्थः न प्राप्यमाणः। यतः तेन किं न कृतमस्ति? अन्तोदात्तः स्वरः न प्रयुक्तः अस्ति इति कृत्वा। अपि तु तेन किं कृतम्? आदि उदात्तः स्वरः प्रयुक्तः इति कृत्वा प्रकृते इदानीं बहुव्रीहि समासः सिद्ध्यमानः। बहुव्रीहि समासत्वात् यः अर्थः तेन अभिमतः सः अर्थः न प्राप्यते। इन्द्रः शातयिता, तर्हि शातयिता इति यद्विशेषणं तद् इन्द्रे अन्वितं भवति इति कृत्वा इन्द्रस्य एव शक्तिवर्धनं भवति इत्यर्थः प्राप्यते, न तु वृत्रस्य। सम्यक् वा? तर्हि इन्द्रेण वृत्रः एव हतः भवति इत्यर्थः अन्ततो गत्वा अत्र प्राप्यते इन्द्रशत्रुर्वर्धस्व इत्यनेन किं मन्त्रेण। परन्तु वृत्रेण वस्तुतः तस्य शक्तिवर्धनं भवतु इति कृत्वा यागः आरब्धः आसीत्। इदानीं तु अत्र वस्तुतः किं जातमस्ति? विपरीतः अर्थः सिद्धः। तर्हि सः शब्दः एव तेन इदानीं स्वरतः दुष्टः प्रयुक्तः इति कृत्वा स्वस्यैव मरणं जातम् इति सः शब्दः एव इदानीम् अत्र यजमानस्य हिंसां जनयितवान्। अवगतं वा? स्पष्टम्। एकवारं पङ्क्तिं पठामि, यदि नावगतं चेत् पुनः प्रष्टुं शक्यते। दुष्टः शब्दः
दुष्टः शब्दः स्वरतः वर्णतः वा मिथ्या प्रयुक्तः न तमर्थमाः स वाग्वज्रः यजमानं हिनस्ति यथेन्द्रशत्रुः स्वरतोपराधात्। अस्य श्लोकस्य अर्थः स्पष्टः इति चिन्तयामि सर्वेषां कृतेपि। स्पष्टः खलु? आं महोदय। महोदय, अत्र स्वरेण वर्णनया भ्रष्टः अस्ति। तदेव इन्द्रशत्रु शब्दस्य विषये स्वरस्य अपराधात् सः शब्दः दुष्टः इदानीं। दुष्टः अस्ति। एवं सत्यम्। इन्द्रशत्रु इति शब्दे स्वरदोषः वर्तते। तत्र तेन यजमानेन अन्तोदात्तः स्वरः वक्तव्यः आसीत्, परन्तु सः किं कृतवान्? आदि उदात्तस्वरम् उक्तवान् इदानीं। सम्यक् वा? तर्हि दुष्टः स्वरः तेन इदानीं तत्र प्रयुक्तः वर्तते इति कृत्वा सः शब्दः स्वरतः दुष्टः। अवगतम्? धन्यवादः। अस्तु अस्तु। तर्हि इदानीम् अग्रे पङ्क्तिं पठामि। तर्हि अन्ततो गत्वा अत्र कः विवक्षितः अर्थः इत्युक्ते एतादृशाः ये दुष्टाः शब्दाः सन्ति तेषां शब्दानां प्रयोगः अस्माभिः न कर्तव्यः। अतः तदर्थं व्याकरणस्य अध्ययनं कर्तव्यम्। दुष्टः शब्दः न प्रयोक्तव्यश्चेत् कथं तस्य शब्दस्य साधुत्वम् इति अस्माभिः स्वरः अपि ज्ञातव्यः भवति, तत्र वर्णानामपि ज्ञानं भवेत्। तदा एव वयं किं कुर्मः, किं कर्तुं शक्नुमः? साधुशब्दस्य प्रयोगं कर्तुं शक्नुमः। तर्हि एतादृशाः ये दुष्टाः शब्दाः सन्ति तान् वयं तेषां शब्दानां प्रयोगं वयं न कुर्मः। तदर्थं व्याकरणस्य अध्ययनं कर्तव्यम् इति अग्रे वदति। दुष्टान् शब्दान् मा प्रयुङ्क्ष्महे इति अध्येयं व्याकरणम्। दुष्टशब्दानां प्रयोगः यथा न स्यात् तदर्थं व्याकरणस्य अध्ययनं कर्तव्यम् इति। सम्यक् वा? तत्र प्रतिपकारः किञ्चित् अस्य विवरणं करोति अग्रे। दुष्टः शब्दः इति तत्र मूले श्लोके स्वरतः वर्णतः वा इति शब्दस्य दुष्टत्वं द्विधा उक्तम्। एकं तु स्वरेण वा अथवा वर्णेन वा इति। तर्हि तत्र स्वरतः इति शब्दस्य विवरणं करोति स्वरेण। स्वरतः इत्यस्य स्वरेण यः शब्दः दुष्टः इत्यर्थः विवक्षितः। तत्र स्वरतः इत्यत्र अयं यः शब्दः वर्तते स्वरशब्दः सः आद्यादिगणे पठितः इति कृत्वा आद्यादित्वात् तत्र तसि इति कश्चन प्रत्ययः विधीयते। अतः स्वरतः इति शब्दः श्रूयमाणः। अग्रे मिथ्या प्रयुक्तः इति तत्र मिथ्या प्रयुक्तः न तमर्थमाः इति श्लोके मिथ्या प्रयुक्तः इति शब्दः वर्तते। तस्य कः अर्थः इति अग्रे प्रतिपकारः विवरणं करोति। यदर्थ प्रतिपादनाय प्रयुक्तः ततः अर्थान्तरं स्वरदोषात् प्रतिपादयन् अनभिमतमर्थमाह इत्यर्थः। अर्थात् यः शब्दः वर्तते सः शब्दः तेन शब्देन यः अर्थः प्रतिपादनीयः इत्युक्ते अस्माभिः मनसि एकम् अर्थं निधाय वयं शब्दस्य प्रयोगं कुर्मः। अनेन शब्देन अयम् अर्थः मम विवक्षितः अतः अहं शब्दस्य प्रयोगं करोमि इति। सम्यक् वा? तर्हि शब्देन यः अर्थः वस्तुतः प्रतिपादनीयः सः अर्थः इदानीं स्वरदोषात् वा वर्णदोषात् वा न प्रतिपद्यते, अपि तु अर्थान्तरमेव प्रतिपद्यते। यदर्थ प्रतिपादनाय प्रयुक्तः ततः अर्थान्तरं प्रतिपादयति इदानीं सः शब्दः। किमर्थं? स्वरदोषः तत्र वर्तते इति कृत्वा। सम्यक् वा? तर्हि यदर्थ प्रतिपादनाय प्रयुक्तः ततः अर्थान्तरं स्वरवर्णदोषात् प्रतिपादयन् सः शब्दः अनभिमतम् अर्थात् अभिमतम् अर्थं न प्रतिपादयति इत्युक्ते विवक्षितम् इष्टम् अर्थं न प्रतिपादयति इत्यर्थः। सम्यक् वा? अग्रे सवाग्वज्रः यजमानं हिनस्ति इत्यत्र वाग्वज्रः इति शब्दः प्रयुक्तः। तर्हि तस्य कः अर्थः इति चेत् प्रतिपकारः वदति वागेव वज्रः वाग्वज्रः। किमर्थम् इति चेत् हिंसकत्वात्।
हिंसां जनयति वागेव इदानीं हिंसां जनयति इति कृत्वा वागेव वज्रः हिंसकत्वात् इति वदति। यथा उदाहरणं दर्शयति यथेन्द्रशत्रु शब्दः स्वरदोषात् यजमानं हिंसितवान् इत्यर्थः। सम्यक् वा? तत्र अग्रे वदति इन्द्रस्य अभिचारः वृत्रेण आरब्धः। अभिचारः इत्युक्ते यागः इत्यर्थः। तत्र इन्द्रस्य मरणं भवतु इति धिया वृत्रः स्वस्य शक्तिवर्धनार्थम् एकं यागं करोति। तत्र यागे इन्द्रशत्रुर्वर्धस्व इति मन्त्रः तेन ऊहितः। तत्र यागे क्षम्यतां मन्त्रे इन्द्रशत्रुर्वर्धस्व इति मन्त्रे इन्द्रस्य शमयिता शातयिता वा भव इति तस्य अर्थः। पश्यन्तु अत्र शत्रुशब्दः यः अस्ति सः शमयिता शातयिता इत्यर्थे प्रयुक्तः वर्तते इति वदति प्रतिपकारः, न तु अमित्रम् इत्यर्थे। सम्यक् वा? तत्र इन्द्रस्य शमयिता शातयिता वा भव इति क्रियाशब्दः अत्र शत्रुशब्दः आश्रितः, न तु रूढिशब्दः। सम्यक् वा? शातयिता शमयिता इति क्रियावाचकः शब्दः। यः रूढ्यर्थः अमित्रम् इत्यर्थे विद्यमानः सः अर्थः अत्र न स्वीकृतः वर्तते, सः शब्दः अत्र न प्रयुक्तः इत्याश्रयः। तदाश्रयणे अर्थात् यदि रूढ्यर्थः स्वीक्रियते तर्हि बहुव्रीहि तत्पुरुषयोः अर्थ अभेदः। रूढ्यर्थस्वीकारे तत्पुरुषसमासः वा स्वीकुर्मः बहुव्रीहि समासं वा स्वीकुर्मः उभय समासेपि कोऽपि दोषः नास्ति। अतः प्रकृते रूढ्यर्थः न आश्रियते अपि तु किं यौगिकार्थः एव आश्रियते इति विवक्षा तस्य। अवगतं वा? आं महोदय। अग्रे वदति तत्र अमित्रत्वे सिद्धे सति इन्द्रस्य शत्रुर्भव इत्यत्र अर्थे प्रतिपाद्ये अन्तोदात्ते प्रयोक्तव्ये आद्युदात्तः ऋत्विजा प्रयुक्तः इति अर्थान्तराभिधानात् इन्द्रः एव वृत्रस्य शातयिता सम्पन्नः। वस्तुतः तयोः अमित्रत्वं पूर्वमेव सिद्धम्। अमित्रत्वं सिद्धमिति कृत्वा एव वृत्रः इन्द्रं मारयितुम् इच्छति। तदर्थमेव सः किं करोति? शक्तिवर्धनार्थं यागस्य आरम्भं करोति। तर्हि अमित्रत्वं पूर्वमेव सिद्धमिदानीम्। अतः प्रकृति इदानीं कः अर्थः तर्हि विवक्षितः इत्युक्ते तस्य इन्द्रस्य शातयिता अहं भवेयम् इति वृत्रः चिन्तयित्वा यागं कुर्वन्नस्ति। तर्हि प्रकृते इदानीं शत्रु इति शब्दस्य शातयिता इत्यर्थः प्रतिपादनीयः अस्ति। सः अर्थः तावत् यदि तेन अन्तोदात्तस्वरः प्रयुज्यते तर्हि केवलं प्राप्यते, परन्तु अन्तोदात्ते प्रयोक्तव्ये ऋत्विजा तावत् किं कृतम्? आद्युदात्तस्वरः प्रयुक्तः। अतः इदानीं किं जातमस्ति? प्रकृते अर्थान्तरमेव प्रतिपन्नम्। अर्थान्तरं सिद्धमिति कृत्वा यः इन्द्रः सः एव वृत्रस्य शातयिता सम्पन्नः। वृत्रस्यैव मरणं जातम् इदानीम्। अवगतं वा? आं महोदय, स्पष्टम्। अग्रे इदानीम् एवम् एकः आक्षेपः अत्र क्रियते। एतावत् सर्वं चिन्तनं किमर्थं कर्तव्यं? सम्बोधनविभक्तेः प्रयोगं कुर्मः। सम्बोधनविभक्तेः प्रयोगं कृत्वा किं वदामः? इन्द्रशत्रुत्वस्य च अग्रे किं वदति सः इत्युक्ते इन्द्रशत्रुत्वस्य च विधेयत्वात् सम्बोधनविभक्तेः अनुवाद्यविषयत्वात् इह अभावः इति वदति। अर्थात् अत्र किम् इदानीं तेन वक्तुं गम्यमानमस्ति इत्युक्ते हे इन्द्रशत्रु इति यदि सम्बोधनविभक्तेः प्रयोगः क्रियते तर्हि इन्द्रशत्रुः तावत् वृत्रः एव इति कृत्वा तस्यैव बोधः भविष्यति। तर्हि सम्बोधनविभक्तेः प्रयोगं कुर्मः, तेन च अत्र दोषः एव न भवति खलु कोऽपि इति चेत् प्रकृते सम्बोधनविभक्तेः प्रयोगः कर्तुं न शक्यते। सम्बोधनविभक्तिः कुत्र प्रयुज्यते इति चेत् सम्बोधनविभक्तिः तावत् यत्र अनुवादविषयः यत्र भवति अनुवाद्ये विषये
सम्बोधनविभक्तेः प्रयोगः भवितुमर्हति। यथा इदानीम् एकं वाक्यं प्रयुज्यते, राजा भव युध्यस्व इति। तर्हि तत्र यः राजा सः किं पूर्वं राजा न आसीत् वा? नास्ति, सः पूर्वमपि राजा एव आसीत्। तथापि इदानीं किं क्रियते, भवान् राजा युद्धं कृत्वा तत्र जयं प्राप्नोतु, राजा भूत्वा युद्धं कृत्वा जयं प्राप्नोतु इति तत्र वाक्येन अर्थः विवक्षितः वर्तते। तर्हि किं सः राजा पूर्वं राजा न आसीत् वा इत्युक्ते पूर्वमपि सः राजा आसीत्, तथापि इदानीं किं क्रियते, राजा राजा भव युध्यस्व इति पुनः अनुवादः क्रियते। सम्यक् वा? अतः तत्र किं भवितुमर्हति, सम्बोधनविभक्तेः प्रयोगः भवितुमर्हति, परन्तु अत्र प्रकृते इदानीम् अनुवाद्यविषयत्वं नास्ति। इन्द्रशत्रु इति शब्दे अनुवाद्यविषयत्वं नास्ति। सम्यक् वा? अतः अनुवाद्यविषयत्वाभावात् अत्र सम्बोधनविभक्तिः अपि प्रयोक्तुं न शक्यते। अवगतम्? हरि ओम्। अवगतम् अवगतम्। हा, अग्रे भ्रमामि अस्तु। भ्रमामि किम्? पुनरेकवारम् इतोपि एकवारं वक्तव्यं वा? आं महोदय। अत्र इन्द्रशत्रु इत्यत्र इदानीं स्वरतः दोषः भवति इति कृत्वा खलु वृत्रः स्वयमेव मृतः इत्यर्थः प्राप्तः। इदानीं तत्र मास्तु, तत् कथनमेव मास्तु, सम्बोधनविभक्तेः प्रयोगं कुर्मः। हे इन्द्रशत्रु इति वदामः। सम्यक् वा? हे इन्द्रशत्रु इति यदि वदामः तर्हि तेन कः अर्थः प्राप्यते, वृत्रः एव खलु इन्द्रशत्रुः। तर्हि सः अर्थः इदानीं प्राप्तः भवति। अतः सम्बोधनविभक्तेः प्रयोगं कुर्मः इति चेत् नास्ति, अत्र सम्बोधनविभक्तिः प्रयोक्तुं न शक्यते। किमर्थम् इति चेत् सम्बोधनविभक्तिः तावत् यत्र अनुवादः भवति, अनुवादविषयत्वं यत् अनुवादविषयत्वं सम्बोधनविभक्तेः इति वदति। अनुवादः यत्र भवति अर्थात् पूर्वम् अर्थः सिद्धः। महोदय क्षम्यताम्, अनुवादः विषयः नाम तत्र प्रत्युत्तरक्रिया इति वा? इत्युक्ते तस्य शब्दस्य अर्थः वस्तुतः पूर्वं सिद्धः भवति। सम्यक् वा? तथापि इदानीं पुनः सः शब्दः प्रयुज्यते मया। अस्तु। तर्हि तस्य शब्दस्य अर्थः इदानीं मया नूतनतया उच्यमानः वा? न, तस्य शब्दस्य अर्थः पूर्वमेव कश्चन वर्तते। सम्यक् वा? इदानीं पुनः सः शब्दः मया प्रयुज्यमानः तावदेव, अनुवादः क्रियमाणः तावदेव। अस्तु अस्तु। सम्यक् वा? तादृशः विषयः यत्र भवति तत्र सम्बोधनविभक्तिः प्रयोक्तुं शक्या। तादृशविषयत्वं प्रकृते इदानीं नास्ति, इन्द्रशत्रु इत्यत्र नास्ति। सम्यक् वा? अतः अत्र सम्बोधनविभक्तिः प्रयोक्तुं न शक्यते इति समाधानम्। अतः एवमेव वक्तव्यम्। अस्तु, तर्हि इदानीं किं कुर्मः इत्युक्ते अत्र स्वरः एव मास्तु कोऽपि, एकश्रुत्या वदामः। इन्द्रशत्रुर्वर्धस्व इति यः मन्त्रः ऊहितः, तं मन्त्रम् एकश्रुत्या पठामः। आदि उदात्तत्वमपि मास्तु, अन्तोदात्तत्वमपि मास्तु, तदा कोऽपि दोषः एव न भवति खलु इति चेत् अत्र एकश्रुतिः तावत् यज्ञकर्मणि अजपन्युङ्खसामसु इत्यनेन सूत्रेण वक्तव्या। यदि एकश्रुतिः वक्तव्या तर्हि यज्ञकर्मणि ये मन्त्राः प्रयुज्यन्ते तेषाम् एकश्रुतिः अनेन सूत्रेण विधीयते। सम्यक् वा? परन्तु प्रकृते तावत् यः इन्द्रशत्रुर्वर्धस्व इति यः मन्त्रः ऊह्यमाणः तस्य वस्तुतः मन्त्रत्वं नास्ति, तत्तु अस्माभिः ऊहितम्। सम्यक् वा? तर्हि तस्य ऊह्यमाणस्य मन्त्रस्य अनेन सूत्रेण एकश्रुतिः अपि वक्तुं न शक्यते इति कृत्वा अत्र एकश्रुतिरपि भवितुं नार्हति, अपि तु स्वरसहितः एव, तत्र स्वरसहितमेव उच्चारणं तस्य कर्तव्यं भवति। तत्र च इदानीं स्वरसहितम् उच्चारणं कृतमिति कृत्वा एव दोषः जातः वर्तते इत्यर्थः प्राप्यते। स अयमर्थः अन्तिमपङ्क्त्या उक्तः, ऊह्यमानस्य च अमन्त्रत्वात्। सम्यक् वा? तस्य मन्त्रत्वं नास्ति। किमर्थम् इत्युक्ते सः मन्त्रः अस्माभिः तत्र ऊहितः, वस्तुतः सः मन्त्रः नास्ति इति कृत्वा। ऊह्यमानस्य च अमन्त्रत्वात् यज्ञकर्मणि इति जपादिपर्युदासेन
मन्त्राणाम् एकश्रुति विधीयमाना न इह भवति अनेन सूत्रेण एकश्रुतिः तावत् मन्त्राणां विधीयते सम्यक् वा परन्तु प्रकृते यः इन्द्रशत्रुर्वर्धस्व इति मन्त्रः सः ऊह्यमानः मन्त्रः वस्तुतः सः मन्त्रः न तर्हि अस्य अमन्त्रत्वात् अनेन सूत्रेण एकश्रुतिरपि भवितुं नार्हति सम्यक् वा अतः स्वरसहितमेव उच्चारणं कर्तव्यं भवति स्वरसहितम् उच्चारणं कृतमिति कृत्वा एव अत्र इदानीं यजमानः यः अस्ति सः स्वयमेव हतः तस्य स्वस्यैव हिंसा जाता अवगतं वा अवगतम् प्रायः सर्वेभ्यः अपि स्पष्टम् इति चिन्तयामि यदि एतद्विषये प्रश्नाः सन्ति तर्हि प्रष्टुं शक्यते अन्यथा अत्र समापयामः आचार्य समयः जातः सत्यं सत्यं यदि प्रश्नाः सन्ति चेत् श्वस्तनीयकक्षायां प्रष्टुं शक्नुवन्ति क्षम्यतां श्वः चतुर्दशी वर्तते अतः श्वः परश्वः प्रपरश्वः अर्थात् षष्ठे सप्तमे अष्टमे च कक्षाः न भविष्यन्ति वयं पुनः नवमे दिनाङ्के द्वितीयायां मिलामः इत्येषा प्रार्थना वयम् इदानीं समापयामः योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं ब्रह्म विद्यान्यशिल्पनैपुणम् सर्वेभ्यः धन्यवादाः राम राम धन्यवादः महोदय।